अमात्यवर्णना तस्यामात्या गुणैरासन्निक्ष्वाकोऽस्तु महात्मनः मंत्रज्ञाश्चैङ्गितज्ञाश्च नित्यं प्रियहिते रताः अष्टौ बभूवुर्वीरस्य तस्यामात्या यशस्विनः शुचयश्चानुरक्ताश्च राजकृत्येषु नित्यशः दृष्टिर्जयन्तो विजयः सिद्धार्थो ह्यर्धसाधकः अशोको मंत्रपालश्च सुमन्त्रश्चाष्टमोऽभवत् ऋत्विजौ द्वावभिमतौ तस्यास्तां ऋषिसत्तमौ वसिष्ठो वामदेवश्च मन्त्रिणश्च तदा परे सुयज्ञोऽप्यद जाबालिः काश्यपोऽप्यद गौतमः मार्कण्डेयस्तु दीर्घायुस्तदा कात्यायनो द्विजः एतैर्ब्रह्मर्षिभिर्नित्यं ऋत्विजस्तस्य पूर्वकाः विद्याविनीता ह्रीमन्तः कुशला नियतेन्द्रियाः परस्परानुरक्ताश्च नीतिमन्तो बहुश्रुताः श्रीमन्तश्च महात्मानः शास्त्रज्ञा दृढविक्रमाः कीर्तिमन्तः प्रणिहिता यथावचनकारिणः तेजः क्षमा यशः प्राप्ताः स्मितपूर्वाभिभाषिणः क्रोधात् कामार्थहेतोर्वा न ब्रूयुरनृतं वचः तेषामविदितं किञ्चित् स्वेषु नास्ति परेषु वा क्रियमाणं कृतं वापि चारेणापि चिकीर्षितं कुशला व्यवहारेषु सौहृदेषु परीक्षिताः प्राप्तकालं तु ते दण्डं धारयेयुः सुतेष्वपि कोशसंग्रहणे युक्ता बलस्य च परिग्रहे अहितं वापि पुरुषं न विहिंस्युरदूषकम् वीराश्च नियतोत्साहा राजशास्त्रमनुव्रताः शुचीनां रक्षितारश्च नित्यं विषयवासिनां ब्रह्मक्षत्रमहिंसन्तस्ते कोशं समवर्धयन् सुतीक्ष्णदण्डाः सम्प्रेक्ष्य पुरुषस्य बलाबलं शुचीनामेकबुद्धीनां सर्वेषां सम्प्रजानतां नासीत्पुरे वा राष्ट्रे वा मृषावादी नरः क्वचित् कश्चिन्न दुष्टस्तत्रासीत् परदाररतो नरः प्रशान्तं सर्वमेवासीद्राष्ट्रं पुरवरं च तत् सुवाससः सुवेशाश्च ते च सर्वे सुशीलिनः हितार्थं च नरेन्द्रस्य जाग्रतो नयचक्षुषा गुरौ गुणगृहीताश्च प्रख्याताश्च पराक्रमे विदेशेष्वपि विख्याताः सर्वतो बुद्धिनिश्चयात् सन्धिविग्रहतत्त्वज्ञाः प्रकृत्या सम्पदान्विताः मंत्रसंवरणे युक्ताः श्लक्ष्णाः सूक्ष्मासु बुद्धिषु नीतिशास्त्रविशेषज्ञाः सततं प्रियवादिनः ईदृशैस्तैरमात्यैश्च राजा दशरथोऽङ्गः उपपन्नो गुणोपेतैरन्वसासद्वसुन्दराम् अवेक्षमाणश्चारेण प्रजा धर्मेण रञ्जयन् प्रजानां पालनं कुर्वन्न धर्मं परिवर्जयन् विसृतस्त्रिषु लोकेषु वदान्यः सत्यसङ्गरः स तत्र पुरुषव्याघ्रः ससास पृथिवीमिमां नाद्यगच्छद्विशिष्टं वा तुल्यं वा शत्रुमात्मनः मित्रवान्नतसामन्तः प्रतापहतकण्टकः स ससास जगद्राजा दिवं देवपतिर्यता तैर्मन्त्रिभिर्मन्त्रहिते नियुक्तैरर्वृतोऽनुरक्तैः कुशलैः समर्थैः स पार्थिवो दीप्तिमवापयुक्त स्तेजोमयैर्गोभिरिवोदितोऽर्कः इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 7मः सर्गः।